पुराणानि पुष्पाणि पूजार्थं प्रतिगृह्णामः। गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। गुरुभ्यो नमः श्री परात्पर गुरुभ्यो नमः। कस्तूरे तिलकमललाट भटले बादशाहले नासारे वरमौलिकं करतले वेणो करे कंकणं सर्वांगे हरिचन्दनं सुललितं कंठे नवतारुणी गोपाल देवरिवेशितो विजयते गोपाल चूडामणि देवाय गोब्राह्मणिताय च जगद्धिताय कृष्णाय गोविन्दाय ओम एकधा पुरुषा सहस्राक्षाः सहस्रपाद सभूमिद्गुं सर्वातस्पृतवात्या तिष्ठद्दासाङ्गोलम् पुरुष एवेदग्गुम्मा एतावान् तत्त्वशेषाणां जगन्नेनामिरोहति एतावानस्य महिमातोच्यायास्रपूरुकः आरस्य विस्ताभूतानि त्रिपादस्यामृतं दिवि श्रीपादोर्ध्वपुरैर्पुरुकः पादस्येह भवद्पुनः ततो ग्रामशासनानसने अभि ततो विराजजायत विराजो अभिपूर्वः सजानो अध्यक्ष्य भूमिमधो पुरः तस्माच्च सर्वभूतः संरतं परिगदाजयम् पशूनां सकले वायव्यानारण्याभ्याम्याश्चये तस्माच्च सर्वभूतः शुचः सामानि जनिरे छन्दागुंसे जनिरे तस्माच्च तस्माच्च चत्पुरुषेण